नमः सविद्रे जगदेकचक्षुषे जगत्प्रसूतिस्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरिञ्चि नारायण शङ्करात्मने ध्यानम्। नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वित संभवात्मने सहस्रयोगोद्भव भावभागिने सहस्रसंख्या युगधारिणे नमः। यन्मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यम्। यन्मण्डलं देवगणैः सुपूजितं विप्रैः स्तुतं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यम्। यन्मण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमय दिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यम्। यन्मण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यम्। यन्मण्डलं व्याधिविनाशदक्षं यद्रुग्यर्जुः सामसु सम्प्रगीतं प्रकाशितं येन च भूर्भुवस्सुवः पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्गाः यद्योगिनो योगजुषां च सङ्घाः पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्यादिपमर्त्यलोके यत्कालकालाद्यमन्नादिरूपं पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कालकल्पक्षयकारणं पुनातु मां तत्सवितुर्वरेण्यम्। यन्मण्डलं विश्वसृजं प्रसिद्धम् उत्पत्तिरक्षाप्रलयप्रगल्भं यस्मिन् जगत्संहरते अखिलं च पुनातु मां तत्सवितुर्वरेण्यम्। यन्मण्डलं सर्वगतस्य विष्णोः आत्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरयोर्गपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं वेदविदोपगीतं यद्योगिना योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यम्। सूर्यमण्डलस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते।
इति श्रीभविष्योत्तरपुराणे श्रीकृष्णार्जुन संवादे सूर्यमण्डलस्तोत्रं सम्पूर्णं। सन्मङ्गलानि भवन्तु, जगत्कल्याणमस्तु।